श्रीकृष्णाष्टकं वसुदेवसुतं देवं कंसचानूरमर्धनं देवके परमानन्दं कृष्णं वन्दे जगद्गुरुम् अतसीपुष्पसङ्काशं हारनूपुरशोभितं रत्नकङ्कनकेयूरं कृष्णं वन्दे जगद्गुरुं कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननम् विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरम् मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजम् बर्हि पिञ्चावचूडाङ्गं कृष्णं वन्दे जगद्गुरुम् उत्फुल्लपद्मपत्राक्षं नीलजीमूतसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुम् रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं गोपिकानां कुचद्वन्दाकुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं श्रीवस्ताङ्कं महोरस्कं वनमाला विराजितं शङ्खचक्राधरं देवं कृष्णं वन्दे जगद्गुरुम् कृष्णाष्टकमिदं पुण्यं प्रातरुद्धाय यः पठेत् कोटिजन्मा कृतं पापं स्मरणेना विनश्यति